इष्टं सत्रं पैरक् सत्रम्। या नमो नमः देवी महोदय। सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वयं भारतीय परंपरायां जीवामः। भारतीय परंपरायां हिंदी मासेषु इदानीं फाल्गुन मासः अद्य आरभ्यते। अतः फाल्गुन मासस्य एका विशेषता अस्ति। वयं प्रतिदिनं प्रातः उत्थाय यदि स्नानं कुर्मः अस्माकं शरीरस्य यः तापमानः अस्ति सः सर्वोत्तमः तापमानः। इत्युक्ते सम्पूर्णे दिने वयं कुत्रापि अटामः अस्मिन् मासे, किन्तु प्रातः उत्थाय यदि स्नानं कुर्मः तर्हि इतोपि अस्माकं शरीरे स्फूर्ति भवति। अतः संस्कृतम् उक्त्वा अपि वयं स्फूर्तिवन्तः भवामः। अतः अद्यतन सत्रमपि तादृशं सत्रम्। अस्मिन् सत्रे यस्य वाणीं वयं शृणुमः तां वाणीं श्रुत्वा अपि स्फूर्तिः आगच्छति एव शरीरे। अतः अद्यतन सत्रं हर्षोल्लासेन अहं प्रारम्भं करोमि। सर्वप्रथमं वयं वैदिक मंगलाचरणं गुजरात गुरुकुल छात्राणां द्वारा शृणुमः। गुजरात गुरुकुल छात्राः अत्र वैदिक मंगलाचरणं कुर्वन्ति। वाह, बहुशः धन्यवादः भवतां सर्वेषां
यदा एषा ध्वनिः अस्माकं कर्णे भवति तदा वयं तथा अस्माकं भारतीयपरम्परां स्मरामः। यथा ऋषिमुनिद्वाराणाम् एषा ध्वनिः आचरिताः भवति, तादृशः ध्वनिः अत्र इदानीं तकनीकी माध्यमेन अपि श्रूयमाणः। बहु सुन्दरम्, उत्तमम्। अग्रे अस्मिन्नेव क्रमे वयं लौकिकमङ्गलाचरणं शृणुमः। लौकिकमङ्गलाचरणाय अहं निवेदयामि विकासशुक्लमहोदयाय। महोदय आगच्छति, सरस्वतीवन्दनां करोति। अस्तु, सर्वेभ्यो नमो नमः। हरि ओम्। चित्रमुद्घाट्य करोति वरम्। अस्तु। या कुन्देन्दु तुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा। शुक्लां ब्रह्मविचारसारपरमाम् आद्यां जगद्व्यापिने क्षम्यताम्। शुक्लां ब्रह्मविचारसारपरमाम् आद्यां जगद्व्यापिने वीणापुस्तकधारिणीमभयदां जाड्यान्धकारापहाम् हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां विद्याप्रदां शारदा शारदां भोज वदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिं क्रियात्। श्रीवाग्देवी सरस्वत्यै नमः। धन्यवादः। बहु सुन्दरम्, उत्तमं। मातुः सरस्वत्याः कृपया विना किमपि नास्ति, अतः श्रुत्वा वयम् इतोपि शोभमानाः। अग्रे अस्मिन् क्रमे एव वयं यथा अस्माकं कक्षासु संस्थानगीतिका गीयते प्रतिदिनं, तथा संस्थानगीतिकां श्रोतुम् अहं निवेदयामि गीता सोलङ्की भगिनी। सा आगच्छति, संस्थानगीतिकां गायति। आं महोदय। संस्थानगीतिका श्रुतिसार भार विचार हारं ग्राहयात् प्रतिपलमलं निज संस्कृतिं जनमोहिनीं संवर्धयात् कविकुलकलम् ऋषिमुनिमहापुरुषादिभूषित संस्कृतं जनयच्छ्रुतं संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतम् वसुधादिकविकमनीय रचना सारकं गुणिमन्दिरं भवभूति पञ्चमवेद भारत भाव भावन चन्दिरम् कवि कालिदास कला कलापमदर्शयत् कवि संस्कृतं संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतम्
प्राकृतकवित्वविकासकं मृदुपालिकाव्यविभावकं पुरुषार्थपथसंसर्जकं प्रादेशिकं गुरुदर्शकं भाषाप्रसारणधर्मलीनमलौकिकं बुधभावितं संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतम् योगप्रयोगपुरोहितादिसुराष्टवैभवरक्षकम् नेत्रानिमीलितचक्षुषां धृतमेव नेत्रविमोचकम् साहित्यदर्शनमूलभित्तिनवीनकविगुणशोधकम् संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतम् संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतम् अस्तु सर्वेभ्यो नमो नमः। बहु सुंदरम गीता सोलंकी भगिनी धन्यवादः। मनः तो करोति वयं शृणुमः एव समाप्तम् एव न भवेत्, किन्तु स्वागतं अस्माकं महोदय। क्रमः अस्ति, समयस्य बाध्यता अस्ति, अतः धन्यवादः भगिनी पुनः एकवारम्। स्वागतं महोदय। अग्रे अग्रे वयं संस्कृत श्लोकानां वाचनं शृणुमः। तस्य कृते खुशबू भगिनी अहं निवेदयामि सा आगत्य अत्रैव श्लोकवाचनं कुर्यात्। महाकवि कालिदास द्वारा विरचित चित्रम् उद्घाट्य। महाकवि कालिदास द्वारा विरचित मेघदूतम विरह गीत अहं श्लोकं वाचनं करोमि। कश्चित् कान्ता विरह गुरुणा स्वाधिकारात् प्रमाथ सापेना साङ्गमितमहिमा वैश्यभोगेण भर्तु यच्छश्चक्रे जनकतनया स्नानपुण्योदकेषु स्निग्धछाया तरुषु वसतिं रामगिर्याश्रमेषु तस्मिन्नद्रौ कतिचिदबला विप्रयुक्तसकाम् नीत्वामासां कनकवलया भ्रंसरिक्तप्रकोष्ठ आषाढस्य प्रथमदिवसे मेघमाश्लिष्टसानुं वप्रक्रीडा परिणतगज प्रेक्षणीयं ददर्श। धन्यवाद महोदय जी। अस्तु। वाह, कुसु भगिनी पुनः धन्यवादः। यथा किं नाम आसीत् महोदयः तस्याः या आषाढ़ मासे यस्य कृते हेममालिनी गायति स्म विशालाक्षी, एवं प्रतिभाति की यक्षिणी एव गायति स्म, तथा रुदनावस्था। बहु शोभनम्।
धन्यवादः। पश्यन्तु तकनीकी व्यवस्था ऐसा कियती धन्यवादः महोदय। प्रभावशालिनी अस्ति। बहु उत्तमम्। अग्रे वयं आम्। स्वागतगीतार्थं लक्ष्मी गुप्ता भगिन्यै निवेदिष्यामः। सा आगच्छति, स्वागतगीतं गायति। स्वागतम् आनंद मंगल मंगलम् सतचित भारत भारतम् आनंद मंगल मंगलम् स्वागतम् अति स्वागतम् आनंद मंगल मंगलम् सतचित भारत भारतम् आनंद मंगल मंगलम् ऋषिकुल राम त्वं रमते त्वयि सुचिता मुदिता सत्वरता सुशोभिता त्वयि अधिगते मानवता ऋजुता शुभता अभिनन्दनम् अभ्यागतम् अभिनन्दनम् अभ्यागतम् आनन्दमङ्गल मङ्गलम् स्वागतम् अति स्वागतम् आनंद मंगल मंगलम् अभ्यासिता विद्या सर्वा अनुचरितव साधना अयाचिता ते मनोरथा निःश्रेय मार्गे दीक्षिता अकम्पितं ते मनः प्रदीपम् अकम्पितं ते मनः प्रदीपम् आनन्दमङ्गलमङ्गलम् स्वागतम् अति स्वागतम् स्वागतम् अति स्वागतम् आनन्दमङ्गल मङ्गलम् मोहनिशा अपगता विलसितम् मनः शुभम् अति विश्वरम् आगते त्वयि आगतम् ज्ञानम् अनन्तं शाश्वतम् श्रेयं कामानता वयम् श्रेयं कामानता वयम् आनन्दमङ्गलमङ्गलम् स्वागतम् अति स्वागतम् आनन्दमङ्गलमङ्गलम् सतचित भारत भारतम् सतचित भारत भारतम् आनन्दमङ्गलमङ्गलम् आनन्दमङ्गलमङ्गलम् धन्यवाद महोदय। वाह, धन्यवादः भगिनी।
एकैका प्रस्तुति अहं चिन्तयामि ईश्वरेण तथा अत्रैव निश्चयीकृता अस्ति, यतः वयं मोदमानाः प्रस्तुतिं श्रुत्वा। अग्रे अस्माकं कक्षासु ये समन्वयकाः सन्ति, सः समन्वयगणः, तस्मिन् समन्वयगणे अहं दिव्यरञ्जन महोदयाय निवेदयामि, महोदय आगत्य अतिथिपरिचयं स्वागतभाषणं च करोति। ओम पावकान्ह सरस्वती वाजेभिर्वाजिनीवती यज्ञं वष्टो धिया वसुः। ओम शांति शांति शांति। महोदय, हर्षस्य विषयः यत् उत्तर प्रदेश संस्कृत संस्थानेन आयोजितायाः संस्कृत भाषा शिक्षण कक्षायाः अंतर्गतं प्रेरणासत्रम् एतत् समायोज्यते। तत्र अद्यतन सत्रे यस्य महोदयस्य वयं प्रेरणां प्राप्स्यामः, ये अद्य अस्मान् किमपि स्ववचोभिः प्रेरयिष्यन्ति, सः महोदयः वर्तते डॉक्टर नारायणदत्त मिश्र महोदयः। महोदयं संस्कृतलेखकः, पत्रकारः, प्रवाचकः अथ च मुख्यसम्पादकः, गीतानुवादकः। डीडी न्यूज़ मध्ये महोदयः सेवां सम्प्रत्यपि करोति। मूलतः झारखंड राज्यस्य हजारीबाग जनपद वास्तव्यः। महोदयस्य शिक्षा सस्वर्णपदकं प्राक् शास्त्रीतः आरभ्य विद्यावारिधि PhD यावत् केन्द्रीय संस्कृत विश्वविद्यालयतः जवाहरलाल नेहरू विश्वविद्यालयतश्च अभवत्। इतदनन्तरं दिल्ली विश्वविद्यालयस्य सेंट स्टीफन्स महाविद्यालये अध्यापनस्यापि अनुभवः अस्ति। महोदयः व्याकरण साहित्य धर्मदर्शन इतिहासादि विषयान् आधृत्य न केवलं भारते अपितु थाईलैंड, कनाडा इत्यादिषु देशेष्वपि शोधपत्राणि प्रस्तूय विविधासु परियोजनासु भागं गृहीत्वा प्रशस्तिं प्राप्तवान्। महोदयेन लिखितः एकः शोधग्रन्थः व्याकरणसाहित्यशास्त्रदृशा लिङ्गवचनविमर्शः इत्येषः शोधग्रन्थः केन्द्रीयसंस्कृतविश्वविद्यालयपक्षतः प्रकाशितो वर्तते। अथ च 2021 तमे वर्षे गोवा राज्ये केन्द्रीय सूचना प्रसारण मंत्रालयेन भारत सर्वकारेण आयोजिते अन्ताराष्ट्रीय चलचित्र महोत्सवे महोदयस्य विशेषं योगदानम् अवलोक्य महोदयः पुरस्कारम् अपि प्राप्तवान् अस्ति। तत्र परिचयं तु किं वा अधिकं कारयामि, साक्षात् यदा वयं महोदयस्य प्रेरणां प्राप्स्यामः स्वयमपि अनुभविष्यामः। यावत् व्याख्यानं यावत् वा परिचयं कारयामि तावदेव स्वल्पम्। संस्कृतजगति एकः विशिष्टः विद्वान् एव वर्तते महोदयः। अस्माकं महत् सौभाग्यं महोदयस्य सान्निध्यं वयमद्य प्राप्स्यामः। उत्तरप्रदेश संस्कृत संस्थान पक्षतः महोदयस्य अहं हार्दं स्वागतं व्याहरामि। अथ च अत्र समुपस्थितानां समेषामपि
संस्थानस्य सम्माननीयानां पदाधिकारिणां समन्वयकानाम् अस्माकं प्रशिक्षकाणां च हार्दं स्वागतं व्याहरामि। अथ च यान् विना एषा योजना एतत् सत्रं कदाचित् न सम्भवेत् तादृशाणां समेषामपि सरस्वती साधनतत्पराणां छात्राणां हार्दं स्वागतं व्याहरामि। यद्यपि भवन्तः समेपि संस्कृतसंस्थानेन परिचिताः सन्ति, पुनरपि संस्थानस्य किञ्चित् वृत्तम् अत्र प्रस्तौमि। यदारभ्य संस्थानस्य स्थापना अभवत् तदारभ्य एकमेव लक्ष्यं संस्कृतभाषायाः प्रचारप्रसारः। कथं संस्कृतभाषा अस्माकं दैनन्दिनव्यावहारिकी भाषा भवतु इति धिया सर्वाण्यपि कार्याणि भवन्ति। यथा कार्येषु बह्व्यः योजनाः, योजनासु एका इयं महत्वपूर्णा योजना ऑनलाइन माध्यमेन संस्कृतभाषाशिक्षणम्। अनया योजनया न केवलं भारतात् अपितु विदेशादपि छात्राः लाभान्विताः भवन्ति। एषा योजना प्रतिमासं 20 दिवसात्मिका कक्षा अनया योजना प्रचलति। तत्र प्रातः 8 वादनादारभ्य रात्रौ 9 वादनपर्यन्तं सततं कक्षाः भवन्ति। तत्र छात्राः स्वसौविध्यानुगुणं समयं चित्वा संस्कृतभाषां पठन्तः सन्ति। तथैव ऑफलाइन माध्यमेन गृहे गृहे संस्कृतम् इति योजनया ऑफलाइन माध्यमेन अपि सम्पूर्णे उत्तरप्रदेशे प्रायः सर्वेष्वपि जनपदेषु छात्राः लाभान्विताः भवन्ति। तथैव ऑफलाइन माध्यमेनैव योग पौरोहित्य ज्योतिष प्रशिक्षणम् अपि निःशुल्कत्वेन प्रदीयते। प्रायः बहुषु स्थलेषु बहुषु जनपदेषु संस्कृत सम्मेलनानि, संस्कृतगोष्ठयः अथ च छात्रान् प्रोत्साहयितुं छात्राणां कृते प्रतियोगिताः, अस्माकं ये विद्वांसः सन्ति तेषां विदुषां सम्माननकार्यक्रमः अथ च पत्रपत्रिकाणां प्रकाशनम् एतादृशानि बहूनि कार्याणि भवन्ति। मुख्यम् एकमेव उद्देश्यं संस्कृतभाषायाः प्रचारप्रसारः। वयं समेपि संस्कृतसम्भाषणे समर्थाः भवेमः कथञ्चिदपि। अस्माकं या भारतीयभाषा अस्ति एषा संस्कृतभाषा अस्माकं समेषामपि व्यवहारिकी भाषा भवतु। तत्र भवन्तः समेपि सहायकाः। भवन्तः न भवेयुः चेत् कदाचित् लक्ष्यपूर्ति न भवेत्। अतः भवन्तः स्वयं पठन्ति, अन्यान् अपि अत्र प्रेरयन्तु, तेपि पञ्जीकरणं कुर्युः, तेपि संस्कृतं पठेयुः, संस्कृतभाषां पठेयुः। पुनरेकवारम् एतदेव विनिवेद्य भवतां समेषां संस्थानपक्षतः स्वागतं व्याहरन् स्वां गिरां विरमामि। धन्यवादः। महोदयाय बहुशः धन्यवादः। अस्माकं कक्षासु के गतिविधयः भवन्ति, वयं तान् गतिविधीन् पश्यामः एव। इदानीम् अनुभवकथनमाध्यमेन शशाङ्क महोदयः आगच्छति, वदति अस्माकं कक्षायां कथम् अनुभवः अस्ति तस्य। गुरु ब्रह्मा गुरु विष्णु गुरुदेवो महेश्वरः गुरु साक्षात् ब्रह्म तस्मै श्री गुरुवे नमः। सर्वेभ्यो नमो नमः।
मम अनुभव कथनम संस्कृतस्य सौंदर्य श्रुत्वा मम हृदयं हर्षेण पूर्णम् अभवत्। अस्तु भाषायाः गूढं ज्ञानं संस्कृतं महत्त्वं च दृष्ट्वा मम अध्ययनं प्रेरितम्। संस्कृतं केवलं भाषा नास्ति, अपितु ज्ञानस्य समुद्रः अस्ति। वेदाः, उपनिषदः, काव्यानि च अस्मिन्नेव लीनानि सन्ति। अतः सर्वे अपि एतां भाषां पठित्वा भारतस्य दिव्यं वैभवं ज्ञातुं शक्नुवन्ति। अतोऽहम् इच्छामि यत् सर्वे संस्कृतं पठन्तु, भारतस्य संस्कृतिं च सम्यक् अवगच्छेयुः। धन्यवादः। जयतु संस्कृतं, जयतु भारतम्। बहु धन्यवादः महोदयस्य। इदानीं यस्य क्षणस्य वयं प्रतीक्षां कुर्मः तत् क्षणं तु आगच्छति एव। एकं गीतं श्रुत्वा गीतात् परं साक्षात् महोदयस्य वचोभिः वयं प्रेरिताः भविष्यामः। अतः गीताय अहं निवेदयामि प्रतिमायै। प्रतिमा आगच्छति। नमो नमः महोदय। चित्रं मनसा सततं स्मरणीयं, वचसा सततं वदनीयं, लोकितं मम करणीयं। मनसा सततं स्मरणीयं, वचसा सततं वदनीयं, लोकितं मम करणीयं। न भोगभवने रमणीयं, न च सुखशयने शयनीयं। न भोगभवने रमणीयं, न च सुखशयने शयनीयम्। अहर्निशं जागरणीयं, लोकितं मम करणीयं। लोकितं मम करणीयं। न जातु दुःखं गणनीयं, न च निज साख्यं मननीयं। न जातु दुःखं गणनीयं, न च निज साख्यं मननीयं। कार्यक्षेत्रे करणीयं, लोकितं मम करणीयं। लोकितं मम करणीयं। दुःख सागरे तरणीयं, कष्ट पर्वते चरणीयं। दुःख सागरे तरणीयं, कष्ट पर्वते चरणीयं। विपेते विपणे भ्रमणीयं, लोकितं मम करणीयं। लोकितं मम करणीयं। गहनारण्ये घनान्धकारे बन्धुजनाये ते स्थितगहरे। गहनारण्ये घनान्धकारे बन्धुजनाये स्थितगहरे। तत्र मया सञ्चरणीयं, लोकितं मम करणीयं। लोकितं मम करणीयं। मनसा सततं स्मरणीयं, वचसा सततं वदनीयं। लोकितं मम, लोकितं मम, लोकितं मम करणीयं। मम करणीयं, मम करणीयं। धन्यवाद महोदय।
प्रतिमा भगिनी धन्यवादः। मधुरं गीतं श्रुत्वा वयं सर्वे चलामः डॉक्टर नारायण दत्त मिश्र महोदयस्य समीपे। महोदयस्य वचांसि श्रुत्वा वयं प्रेरिताः भविष्यामः। अतः अहं निवेदयामि डॉक्टर नारायण दत्त महोदयाय। नमो नमः। अत्र भवद्भ्यः सर्वेभ्यः येऽपि अत्र उपस्थिताः तत्र विद्वद्वरेण्याः छात्राः अध्यापकाः अथ अन्ये येऽपि संस्कृतानुरागिणः तेभ्यः समेभ्यः अपि मम नमः। साम्प्रतम् अहं संस्कृतं श्रावं अत्र ये तत्र संयोजकाः सन्ति, ये धन्यवादवचनं ये ज्ञापितवन्तः, तेषां तत्र स्निग्धं मधुरं शुद्धं भाषास्वरूपं श्रुत्वा मम मनसि तत्र प्रसन्नता समागता यत् वस्तुतः संस्कृतं नूनं जीवति, सञ्जीवयति अपि अन्यान् तत्र उपस्थिताः ये सन्ति तान् जनान्। तावत् संस्कृतस्य कस्मिन् विषये नाम संस्कृतविषये तत्र वक्तव्यं मया यदि तावत् गणेशमहोदयः मया पृष्टः आसीत् यत् कः विषयः स्यात् इति, तर्हि महोदयेन उक्तं वस्तुतः नाम कश्चिदपि विषयः स्यात् तत्र भवान् तत्र वदेत् इति। तर्हि अहम् अधिकं तत्र विषयगाम्भीर्यम् अत्र न आनयामि। वस्तुतः यथा अत्र भवन्तः संस्कृतस्य प्रयोगं कुर्वन्तः सन्ति अथ अन्यान् प्रेरयन्तः सन्ति, अत एव तादृशमेव विषयं नाम संस्कृतस्य कीदृशं माहात्म्यं सर्वत्र अस्ति, साम्प्रतिके काले कथमिव तत्र माहात्म्यं गीयते अथ यदि माहात्म्यगानम् अपि भवति तर्हि केवलं नाम शब्दशः गीयते वा तत्र अर्थशः वा इति अहं तावत् एतस्मिन् विषये एव चर्चितुं कामः। मम तत्र वस्तुतः अध्ययनाध्यापनानुभवः JNU इत्यत्र नाम अस्ति पूर्वकालिकः अनुभवः। तर्हि इदानीमेव श्रुतवान् यत् वस्तुतः यथा एकेन तत्र वक्त्रा उक्तं यत् संस्कृतं ज्ञानभाषा अस्ति। साधारणतः एतत् एव नाम वाक्यं यदि कश्चित् गृह्णाति तर्हि प्रायशः पूर्वपक्षिणः ये भवन्ति तदा अहमपि अनुभूतवान्, ये संस्कृतं न जानन्ति ते सर्वथैव च प्रतिपादयन्ति यत् संस्कृतं ज्ञानस्य भाषा न तु तत्र व्यवहारभाषा अथवा नाम ये न जानन्ति ते नाम ईदृशं व्यवहारं प्रदर्शयन्ति। यदि कश्चित् जानीयात् नाम संस्कृतस्वरूपं व्यवहारभाषा सम्भाषणभाषा नाम वस्तुतः संस्कृतम् इति यदि कश्चित् जानीयात् तर्हि नाम ईदृशं तत्र वचनं न नाम असौ तत्र प्रयोजयेत् इति अहं तत्र अनुभवामि। तस्मिन् काले 2012 वर्षे इदानीं नाम 13 वर्षाणां वस्तुतः समयः अतीतः। तस्मिन्नपि काले मया छात्रानुभवः यः अस्ति तस्य स्मरणम् अहं करोमि। तदानीं नाम समूहविशेषः तत्र सङ्घटितः आसीत्। अस्माकं येपि सहयोगिनः आसन् ते तत्र सङ्घटनमेकमेव तत्र निर्मितवन्तः आसन्। तेषां कथनमासीत् यत् संस्कृतं वस्तुतः अनुवादमात्रेण एव ज्ञातुं शक्यते, वृथा तत्र प्रलापः ये संस्कृतं जानन्ति ते कुर्वन्ति इति। अहं यतोहि मित्रत्वात् जानामि स्म यत् वस्तुतः एतस्य तत्र तत्त्वं केवलं स्वनैयून्यं यदस्ति तस्य तत्र गोपनम् एव अस्ति। केवलं ये जानन्ति तेषामपि अपरा कथा आसीत्, ये संस्कृतं जानन्ति इदानीमपि सा एव कथा अस्ति। ये संस्कृतं व्यवहर्तुं सर्वथा समर्थाः ते तत्र स्वपक्षे एव दृढा भवन्ति। नाम अस्माकं समेषामपि इयं स्थितिः भवति यत् एकमेव पक्षमाश्रित्य तत्र वादं तत्र वयम् आरभामहे अथ एकस्मिन्नेव तत्त्वे दृढा भूत्वा किमपि तत्र सारं वयं वदामः इति। वस्तुतः नाम पक्षद्वयम् आश्रित्य अस्माभिः किमपि निर्णेतव्यं। नाम तत्रापि न्यूनता भवितुमर्हति। केवलं यदि तेषां यदि कथनमस्ति यत् संस्कृतज्ञाः येऽपि सन्ति ये पारम्परिकाः ते केवलं
शास्त्रादीनामेव उद्धरणपुरस्सरं संस्कृते व्यवहर्तुं सर्वथा सिद्धाः दरीदृश्यन्ते इति तावत् नाम यतोहि राष्ट्रीयसंस्कृतसंस्थानस्य भूतपूर्वः छात्रः अहं, तर्हि अहं जानामि यदि कश्चन तत्र व्याकरणाचार्यः अस्ति, वैयाकरणः अस्ति, मीमांसकः वा अस्ति, तर्हि असौ संस्कृतभाषणे केवलं स्वशास्त्रे एव दक्षः भवति अधिकः इति नाम अन्येपि अत्र ये उपस्थिताः सन्ति तेपि अनुभवेयुः। परन्तु एवं नास्ति यत् एतेन कथनमात्रेण मदीयेन ते सर्वे पारम्परिकाः एकस्यामेव श्रेण्यां मया तत्र पातिताः इति। तत्र बहवः भवन्ति ये शास्त्रधुरन्धराः भवन्ति, व्यवहारनिष्णाताः भवन्ति, नाम संस्कृतप्रयोक्तारः विशिष्टाः भवन्ति, तर्हि अस्माभिः तथा विधैः भाव्यम् इति नाम मम अनुभवः तस्मिन् काले अपि आसीत्, इदानीं दृढः सः अनुभवः जातः। तर्हि येऽपि संस्कृतव्यवहर्तारः सन्ति, संस्कृतप्रयोक्तारः सन्ति, तेषां मनःसु नाम एतत् तथ्यं नूनम् आगच्छेत्, न्यूनातिन्यूनम् आगच्छेत् यत् संस्कृतं नाम तदैव, संस्कृतज्ञानं तदैव दृढतरं स्यात् यदा संस्कृतस्य वयं प्रयोक्तारः भवेम। यदि साक्षात् प्रयोक्ता कश्चित् न भवेत्, अनुवादमात्रेण एव अथवा गुरुमुखेन यत्किमपि तत्त्वं नाम सारं मूलं श्रुत्वा एव यदि कश्चित् ज्ञानी भवति नाम, तदानीमपि तस्मिन् ज्ञानगाम्भीर्यं तथाविधं न भवेत् इति नाम सर्वे अनुभवेयुः। अहमपि नाम तेषु नाम जनेषु एकतमः। इदानीम् एतत् तथ्यं तत्र अपहृत्य अहम् एकमपि अन्यमपि विषयं तत्र उत्थापयन् अस्मि। वस्तुतः संस्कृतस्य सर्वत्र एव स्थितिः अस्ति, नाम केवलं भारते 11,000 सन्ति संस्कृतग्रामाः नाम साक्षात् स्वीकृताः। इदानीम् उत्तराखण्डादिषु राज्येषु नाम संस्कृतग्रामाणां यथा सांसदाः तत्र गृह्णन्ति नु ग्रामान्, तद्वदेव इदानीं साम्प्रतं नाम इदानीमपि अन्ये नाम ग्रामाः तत्र दृष्टिपथे आयान्तः सन्ति, परन्तु ततः पूर्वम्, इतः पूर्वम् 11 ग्रामाः तु सन्ति एव ये प्रसिद्धाः, यथा मत्तूरु इत्यादिषु ग्रामेषु नाम इत्यादिषु स्थलेषु तथा समाजस्थितिः दरीदृश्यते। अहमपि तत्र गतवान् आसम्। तदानीं साधारणतः उच्यते यत् सम्पूर्णतः संस्कृतभाषा अत्र व्यवह्रियते नाम, परन्तु कदाचित् सम्पूर्णतः न व्यवह्रियते इति तु नाम तात्विकी स्थितिः। तथापि उच्यते एव यत् तत्र नाम किमपि विशिष्टं तथ्यम् आदाय एव तत्र साधारणतः नियमनं क्रियते, तद्दिशा तत्र प्रसिद्धिः अस्ति यत् संस्कृतग्रामाः एतादृशाः अन्ये अपि 10 सन्ति इति। मम नाम एतत् तत्त्वविस्तरेण, एतत् तथ्यविस्तरेण मम तावत् लक्ष्यम् एतत् यत् एषु दिवसेषु, यतोहि अहं वार्तादिषु अपि तत्र संस्कृतस्थितिं निभालयन् अस्मि, अतएव नाम तत् तत्त्वम् उत्थापयन् अस्मि यत् 11,000 तु सन्ति, परन्तु विरोधिनः तु नाम 11 कोटितः अपि अधिकाः सन्ति। नाम 11 कोटिः तु न्यूना संख्या अस्ति, नाम ततः अपि 11 गुणितम् अपि किमपि अधिकं क्रियेत, तथाविधाः द्वेषकारिणः अपि अन्ये सन्ति। यथा अस्माभिः श्रुतमेव परश्वः यथा मारन् यदस्ति, दयानिधि मारन् इति, असौ संसदि यत् किमपि उक्तवान् सः तु तत्र नाम उपलक्षकः इति वक्तुं शक्यते। अन्ये बहवः सन्ति तथाविधाः ये तथा वदन्ति यत् संस्कृतस्य का स्थितिः, कति वक्तारः नाम तथा न सन्ति अधिकव्यवहर्तारः। तर्हि मया यत् पूर्वम् उक्तं यत् संस्कृतसम्भाषणे ये प्रवीणाः न भवन्ति अथवा जनगणना सन्दर्भे साक्षात् ये न लेखयन्ति स्वनाम, ते एव अत्र नाम भर्त्सनीयाः। इदानीं यावत् नाम 73,000 तदानीम् आसन्, इदानीमपि मन्ये तथा नाम कियन्तः भवेयुः। मन्ये यदि संस्कृतप्रेमिणः अपि तत्र इदानीं नाम स्वनामाङ्कनं कुर्युः, इदानीं यदि जनगणना स्यात् तदानीमपि मन्ये नाम तत्र लहरी स्यात्, नाम यथा वायुलहरी भवति तद्वत् एव मतलहरी स्यात्। तथापि 5 लक्ष 10 लक्षाधिकाः एव जनाः तथा कुर्युः। नाम यत्र नाम इदानीं तु एव 50,000 कोटिसङ्ख्यातः अपि नाम अधिका जनसङ्ख्या
अचिरात् पञ्चवर्षाभ्यन्तरे अग्रिमपञ्चवर्षाभ्यन्तरे भवेत्, तदानीं यदि 5,00,000 10,00,000 वा एव भवेयुः, तस्मिन्नपि नाम सन्देहः स्यात् सर्वदैव अन्येषां ये द्रोहिणः सन्ति संस्कृतस्य ते एवं कथयेयुः। परन्तु इयं तु नाम तेषां द्वेषस्थितिः अस्ति, परन्तु साक्षात् ये संस्कृतप्रयोक्तारः सन्ति ते अधिकाधिकाः भवेयुः, शुद्धप्रयोक्तारः भवेयुः। एवं न केवलं तत्र नाममात्रं ये संस्कृतव्यवहर्तारः एषु दिवसेषु यथा भवन्ति सरलमानकसंस्कृतनाम्ना, तदपि तथा न वरम्। अहमपि सरलसंस्कृतमानकस्य पूर्वं कदाचित् नाम यदा शास्त्रे यथा अहं तत्र अधिकरुचिमान् आसं शास्त्र स्वरूपे, तदानीम् एतत् मह्यं न रोचते स्म, परन्तु एषु दिवसेषु यतोहि जानामि यत् एतस्मिन् प्रकल्पे नाम दूरदर्शनादिषु वार्तावल्यादीनां कार्यक्रमाणां माध्यमेन यदि प्रस्तुतिः क्रियेत, तदानीं नूनं सरलतरं तत्र स्वरूपं संस्कृतस्य भवेत्। तद्दिशा अत्र अहं नाम प्रयोगं कुर्वन् अस्मि। तथापि एतेन तत्र गवाक्षेन सरलसंस्कृतरूपेण गवाक्षेन संस्कृतस्य श्रियः तत्र नाशः जायते बहुधा, यतोहि कश्चिदपि विशेषप्रयत्नं न करोति। मम अद्यतनम् अनुभवम् अहं स्वकीयम् अनुभवम् अहम् इदानीं विषदयन् अस्मि। जर्मनी देशवास्तव्यः कश्चन नाम तत्र प्राध्यापकः, असौ आस्ट्रेलिया देशे गतः, नाम अन्यत्रापि तत्र गच्छति। तत्रत्यः कश्चन छात्रः नाम छात्रसमूहः वा तं निवेदितवान् यत् भारते यथा वार्तादीनां प्रसारणं जायते तत्र क्रियापदानां बहु काठिन्यं तत्र अनुभूयते अस्माभिः। दरीदृश्यते एवं कश्चन नाम शब्दः अस्ति, नाम क्रियापदमस्ति, एवं भूतं तत्र काठिन्यं भवति। तर्हि मम मनसि खेदः जातः। अहं तु साक्षात् मित्रत्वेन तं महोदयं सूचितवान्, असोपि सर्वत्र झटिति स्वीकृतवान्। न महोदय, भवतः कथनं सम्यक्। अहम् एतत् कथितवान् यत् मध्यममार्गी भवितुम् अहम् अभिलषन् अस्मि एषु दिवसेषु। न सन्देहः अत्र मया क्रियते। प्रधानमन्त्रिणो मन्तव्यम् एवं नाहं वदामि, प्रधानमन्त्रिणः मन्तव्यम् एतदेव कथयामि। वर्तते, विद्यते, नाम एतादृशानां पदानां प्रयोगं न करोमि, अस्ति इत्येव करोमि, यतोहि अन्येषामपि तत्र इहा अस्ति यत् वस्तुतः भवान् एवमेव करोतु, अन्यथा संस्कृतस्य हानिः जायते, तर्हि अहं करोमि। परन्तु नाम सत्यामपि ईदृश्यां स्थित्यां यदि कश्चित् वदेत् यत् न दरीदृश्यते, यदि कश्चन नाम तत्र प्रयुक्तवान्, तर्हि असौ कश्चित् जनः नाम ब्रूयात् यत् भवान् तत्र काठिन्यम् आनयति, तर्हि क्लेशः तु जायते एव। यतोहि एतस्य परिपाकः नाम परिपुष्टिः कथं नाम एतस्य भावस्य जाता, यतोहि सरलस्वरूपम् आदाय वारं वारं दृश्यते इत्येव तस्य मते नाम प्रयोगः साधेयान् अस्ति इति। मया उक्तम् आसीत् यत् यदि कश्चित् विशिष्टं पदम् आश्रित्य अहं मो मुदीति नाम यङ् लुङन्तादीनां पदानां प्रयोगं न करोमि, तथापि सन्नन्तानाम् अपि न प्रयोगं करोमि। केवलं यदि दरीदृश्यते, साक्षात् यदि नाम यगादीनां प्रयोगः जातः, आत्मनेपदप्रयोगः जातः, एवं यदि क्रियेत, यदि कश्चन नाम यदि प्रयोगविशेषः अस्माभिः, तर्हि अत्र का हानिः? अत्र तु येऽपि प्रयोक्तारः सन्ति ते अवगच्छेयुः यत् वस्तुतः ईदृशमपि पदम् अस्माभिः ज्ञातव्यं, प्रयोक्तव्यमपि। साक्षात् अस्ति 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 यदि कश्चित् वदति, कदाचित् मध्ये, यतोहि 10 नाम मिनिट्स् इति निमेषः कश्चन शब्दः अत्र मिनिट्स् इत्यस्य कृते नास्ति, अत एव मिनिट्स् इत्येव वदन् अस्मि अहं। यदि एवं भूतः समयः यदर्थम् अस्ति नाम प्रसारणस्य, तत्र यदि नाम वाक्यपञ्चकं पदपञ्चकं वा तथाविधं भवद्भिः आप्तं स्वरूपस्निग्ध नाम स्वरूपे ये अनुरागिणः सन्ति, ते यदि चिन्तयेयुः यत् वस्तुतः अत्र काठिन्यम् आगतं, तर्हि तेषां हानिः, तेषां तत्र मन्दबुद्धेः यत् ते दरीदृश्यते इत्यस्य प्रयोगं ज्ञातुमपि न उत्साहन्ते, ते तत्रापि काठिन्यम् अनुभवन्ति। कदाचित् प्रथमसोपानस्य आरोहणात् पश्चात् द्वितीये सोपाने अस्माभिः तत्र आश्रयणीयं, द्वितीये सोपाने आरोहणीयम् इति यदा धीः स्यात्, तदानीं
नूनमेव संस्कृतस्य प्रगतिः स्यात्। येऽपि द्वेषे रताः सन्ति संस्कृताय, नाम तेऽपि तत्र मौनाः भवेयुः, तत्र तूष्णीकृताः भवेयुः। अन्यथा तु साधारणतः शास्त्रभाषा तु अपगता एव स्यात्। यतोहि यदि कश्चित् यङ्लुगन्तप्रयोगादीनां सिद्धान्तकौमुदी स्थानां धातूनां प्रयोगाणां विषये यदि कश्चित् पश्चात् पठेत् तर्हि तस्य बुद्धौ तु किमपि न आयायात्। सः अवगच्छेत् यत् एतत् नाम इदानीं समयातीतमस्ति, नाम एतत् शास्त्रसन्दर्भादिकं समग्रमपि समयातीतमस्ति, इदानीं किमपि न पठनीयम्, इदानीं विशिष्टं किमपि अन्यत् अपि स्वरूपं शास्त्रस्य आगच्छेत्। इदानीं सा एव तत्र सरणि अनुश्रीयते अपि। बहवः तत्र कथयन्ति अपि यत् सरलं मानकं व्याकरणं, सरलं मानकं पुस्तकान्तरम् अस्माभिः आनेतव्यमिति। मन्ये एतेन संस्कृतस्य वृद्धिः तु जायते एकया नाम तत्र तथा दृष्ट्या, तथापि अपरया दृष्ट्या एवं कथयितुं शक्यते यत् वास्तविकं संस्कृतं व्यपगतं स्यात्। अहं भट्टिकाव्यस्य विषये न वदन् अस्मि, अहं श्रीहर्षस्य कृतिवैशिष्ट्यविषये न वदन् अस्मि, अहं साधारणसंस्कृतस्य वैशिष्ट्यविषये वदन् अस्मि, यत्र तत्र लालित्यं स्यात्, यत्र क्वचित् क्वचित् गाम्भीर्यमपि स्यात्, नाम शब्दप्रयोगसन्दर्भे। यतोहि संस्कृतं नाम तदैव संस्कृतं यदि शब्दप्रयोगसन्दर्भे गाम्भीर्यं स्यात्, लालित्यं स्यात्। लालित्ये अपि यदि कश्चित् काठिन्यम् अनुभूयेत, नाम अनुभवति चेत् तर्हि नाम तस्यैव दोषः न संस्कृतस्य, तस्यैव बुद्धेः तत्र नैयून्यं न संस्कृतस्य इति मनीषा तत्र एतस्मिन् सन्दर्भे। अतः इदानीमहं संस्कृतस्य विषये वदन् आसं यत् संस्कृतस्य सर्वत्र नाम दर्शनं जायते, सर्वत्र नाम केवलं भारते एव न, 11,000 एव सन्ति भारते, सम्पूर्णे भारते एव न, वस्तुतः विदेशेषु अपि संस्कृतस्य स्वरूपदर्शनं जायते। नाम यथा भवन्तः जानन्ति एव यत् प्रतीकरूपेण क्व संस्कृतसाहित्यस्थानां रत्नानां प्रयोगः जातः इति यदि भवान् विभावयति, भवन्तः सर्वे यदि विभावयेयुः, सर्वे जानन्ति एव, तथापि अहं यतोहि चर्चासत्रमस्ति, तत् चर्चासत्रं नाम केवलं संवादसत्रमस्ति इति अहम् उद्भावयन् केवलं स्मारयामि। अचिरादेव प्रधानमन्त्री नरेन्द्रमोदी ब्राजीलदेशे गतवान्, तत्र कश्चन वैदेशिकः वेदमन्त्रस्य नाम बहु सम्यक् उच्चारणं विहितवान्, तत्र पाठं विहितवान्। असौ नाम वाराणसीतः एव नाम संस्कृतं तत्र अधिगतवान्। तस्य यदि कश्चित् तत्र संस्कृतं शृणुयात्, अचिरादेव वार्तावल्यामपि तस्य नाम साक्षात्काराङ्कनं भवद्भिः द्रष्टुं शक्यते। परन्तु मम कथनस्य अभिप्रायः एषः यत् तादृशाः जनाः दक्षिण अमेरिका महाद्वीपे यदि कश्चित् नाम कश्चित् संस्कृते यदि रुचिमान् अस्ति, संस्कृताय तत्र रुचिं धत्ते, तर्हि भारतीयाः ये सन्ति, ये संस्कृतानुरागिणः भूत्वा अपि संस्कृतप्रयोक्तारः न भवितुम् अर्हाः सन्ति, तर्हि कस्य दौर्भाग्यं? भारतस्य, भारतीयजनानामेव। एतस्मिन्नेव सन्दर्भे अहं स्व अध्यापनानुभवं योजयन् अस्मि। चीनदेशवास्तव्या नाम तस्य तु जियांग इति नाम अस्ति, परन्तु अञ्जलि इति अत्र आगत्य नाम परिवर्तितवती। सा इदानीं संयुक्तराज्य अमेरिकादेशे फुल् ब्राइट् स्कालर्शिप् तत्र छात्रवृत्तिं प्राप्नोति, अथ तत्रैव शोधकार्यमपि करोति। असौ केवलं वर्षद्वयार्थं भारते आगता आसीत् यदा अहं JNU इत्यत्र अध्यापयन् आसम्। केवले वर्षद्वये एव असौ तथा संस्कृतं ज्ञातवती यथा अन्ये नाम गुरुकुलीयाः छात्राः संस्कृतं न ज्ञातवन्तः। ते आत्ममुग्धाः आसन् यत् वयं तु गुरुकुलीयाः, अहं तु जानामि, नाम वयं तु जानीमः एव संस्कृतस्य स्थितिं, अत्र एतत् नाम एषः धातुः, एषः प्रत्ययः, एषः उपसर्गः, अत्र हिन्द्याम् उच्यते पंडित पछाड़ इति, यत् अत्र शुद्धं वदति असौ, अहं जानामि एतस्य साधनम् एवं जायते। ते एतत् तु जानन्ति, परन्तु संस्कृतप्रयोगे ते तथा न विज्ञाः जाताः, ते न पटवः तथा भूताः जाताः। परन्तु असौ वर्षद्वये एव सा बालिका चीनदेशवास्तव्या आगत्य संस्कृतं नाम धाराप्रवाहरूपेण वक्तुं समर्था जाता। तर्हि
नाम तदानीं सप्ततिः छात्राः आसन् तत्र। द्वित्राः छात्राः तु नाम श्रेष्ठाः, इदानीमपि ते अध्यापकाः प्राध्यापकाः जाताः नाम वाराणस्यामपि अन्यत्र उत्तरप्रदेशादि महाविद्यालयेषु। परन्तु तत्र येपि नाम 65 येपि अन्ये आसन्, तेषां कृते कीदृशी दुःस्थितिः यत् वर्षद्वयं यावत् यदि कश्चन न वक्तुं प्रभवेत्, कश्चन न लिखितुं प्रभवेत् छात्रत्वादपि, तर्हि नूनं संस्कृताय दुःस्थितिः। अत एव ये संस्कृताय द्वेषभावनां प्रदर्शयन्तः तत्र सर्वत्र नाम दरीदृश्यन्ते, न केवलं संसदि एव, वयं सर्वे अनुभवामः। यदि मेट्रो याने अपि अस्मादृशाः यदि संस्कृतं व्यवहरन्ति तर्हि नाम जनाः एवं पश्यन्ति यत् कश्चन तत्र गृहात् आगतः इति। तथापि अस्माभिः तु उच्यते एव, नूनं सहर्षम् उच्यते, सगौरवम् उच्यते। मन्ये भवन्तः अपि तत्र वदेयुः यत्र भवन्तः गच्छन्ति, यतोहि गौरवभावः तु अस्माकं नाम एतेनैव, यतोहि यत् किमपि तत्र न्यूनतया आप्यते वस्तुतः तदेव नाम स्तूयते इत्यपि तथ्यं सांसारिकमस्ति। तर्हि एतेन तु तत्र लज्जा भावः कथमपि न स्यात्, नास्ति अपि अन्येषु जनेषु इति अहं जानामि। परन्तु मम कथनस्य तावत् विषयः एषः यत् संस्कृतस्य ये प्रयोक्तारः सन्ति ते अधिकविज्ञाः भवेयुः, अधिकसमर्थाः तत्त्वमादाय नाम गरुडस्य तत्र इंडोनेशिया देशे विमानेषु तस्य स्थापनं प्रतीकरूपेण अस्ति। लुफ्थान्सा इति यदुच्यते तस्य वस्तुतः संस्कृतीकरणं यदि क्रियेत तर्हि लुप्तहंसा इति अस्ति, नाम हंसस्य एव स्वरूपं स्वीकृत्य तस्य समवायस्य नाम एव लुफ्थान्सा इति कृतमस्ति। तर्हि नाम थाईलैंड देशे अपि वा इंडोनेशिया देशे अपि यदि भवान् नाम तत्र समीक्षेत तर्हि तत्र भवान् पश्येत् यत् नाम रूप्यकेषु तस्य तत्र गणेशस्य अपि तत्र अत्र महात्मा गान्धेः भवति, तत्र गणेशस्य भवति। एवमेव मध्य-एशिया प्रायद्वीपे अपि वस्तुतः रामायण महाभारतादीनां मञ्चनं जायते। केवलं तत्र वियत्नाम् अथवा लाओस्, कम्बोडिया इत्येतेषु देशेषु एव मञ्चनं जायते एवं नास्ति। बलदेवोपाध्याय महोदयानां यदि कश्चन संस्कृतसाहित्ये इतिहासः पठेत्, एवं नास्ति यत् अधुना अहं नाम यतोहि वार्ताजगतः सम्पृक्तः अस्मि, अत एव साम्प्रतिकमेव अनुभवं वदन् अस्मि इति न। वस्तुतः 50 वर्ष पूर्वमपि ते जनाः जानन्ति स्म, ते विद्वांसः जानन्ति स्म यत् वस्तुतः सर्वत्र विदेशेषु संस्कृतस्य मञ्चनं नाम नाट्यमञ्चनं जायते स्म। कदाचित् नाम स्थानीया भाषा प्रयुज्यते एव, एवं नास्ति यत् साक्षात् संस्कृतभाषा एव सर्वथैव प्रयुज्यते। नाम संस्कृतस्य यानि नाटकादीनि सन्ति, रूपकादीनि सन्ति, तेषु अपि संस्कृतस्य समय एव स्थितिः दृश्यते। मध्ये मध्ये नाम क्षेत्रीयाः भाषाः वा अथवा सामयिक्याः भाषाः वा प्रयुज्यन्ते, एतत्तु वयं पश्यामः एव। परन्तु सत्यामपि स्थित्यां ईदृश्यां संस्कृतस्य स्थितिः न गौणायिता भवति। नाम संस्कृतस्य स्थितिः तत्र प्रमुखा एव। नाम संस्कृतव्यवहारे, संस्कृतमञ्चने, नाट्यादिमञ्चने अथवा संस्कृतसम्बद्धानां प्रतीकानां समेषामपि सम्माननसन्दर्भे अपि नाम ते वैदेशिकाः मन्ये कथञ्चित् अधिकप्रीतिमन्तः तत्र आलक्ष्यन्ते भारतीयानाम् अपेक्षया। भवतु, इयं तु नाम विसङ्गतिः कदाचित् अस्माभिः सर्वत्र दृश्यते। एवं नास्ति यत् तत्र विदेशेषु सर्वमेव समीचीनमस्ति संस्कृतस्य, नाम तत्रापि न्यूनता अस्ति। ते साक्षात् संस्कृतप्रयोक्तारः नाम तथा न भवन्ति। द्वित्राः नूनं सन्ति ये आधुनिकपाणिनिरूपेण तत्र मताः सन्ति। आधुनिकविद्वांसः ये सन्ति ते नूनं ये भारतीयाः विद्वांसः सन्ति, मन्ये कदाचित्
तान् अपि पृष्ठीकुर्वन्ति एवं प्रतिभाति, यतोहि शोधकार्यादिषु तेषां गाम्भीर्यं भवति। अत्र पिष्टपेषणं जायते, नाट्यशास्त्रे एवं निरूपणं, महाकाव्ये एवं निरूपणं, कालिदासस्य उक्तिवैचित्र्यम् अथवा तत्र सुक्तिसौरभ्यं वा एवं यदि अस्ति तर्हि वारं वारम् एतादृशानां विषयाणां नाम शोधकार्यादिषु अन्वितिः दृश्यते अस्माभिः। परन्तु तत्र विरोधभावं स्वीकृत्य नाम किमपि नैयुन्याविष्करणाय वा यदि कश्चन विषयः चीयते शोधार्थं, मन्ये एतेन अपि यदि भवान् नाम देवः अस्ति, तत्रापि यदि कश्चन दोषाविष्करणं करोति, नाम सः सर्वान् गुणान् तस्य देवस्य जानाति, इतः पश्चात् अवगुणान् अपि ज्ञातुम् असौ सिद्धः। अर्थात् यः गुणगरिमाणं तत्र अधिकं जानाति परन्तु अवगुणान् न तथा जानाति, तदपेक्षया असौ एव नाम ज्ञायान्, असौ एव नाम श्रेष्ठः इति वक्तुं शक्यते। तर्हि अस्माभिः शोधकार्यादिषु नाम संस्कृतप्रयोगसन्दर्भे, संस्कृतसमायोजनवैशिष्ट्ये, लेखनसन्दर्भे वा नाम सर्वत्र व्यवहारपथे यत्किमपि दृष्टिपथम् अस्माकम् आयाति, नाम तेषु समेषु अपि क्षेत्रेषु संस्कृतस्य स्थितेः नवीनता नाम कथं स्यात्, संस्कृतस्थितिः नवीना कथं भवेत्, तदर्थं यः प्रयासः नाम तैः क्रियते, तर्हि तेषामपि गुणगानम् अधिकं करणीयम् अस्माभिः। तदानीमेव अस्माकं नाम मनः, अस्माकं चेतः उद्वेलितं भूत्वा किमपि विशिष्टं कर्तुं तत्र प्रयतेत। एवं न यत् अस्तु छात्राः यदि वयं स्मः तर्हि अस्तु JRF इति भवेत् अथवा SRF इति भवेत्, अथवा अध्यापकः अहं भवेयं, वयं भवेम वा प्राध्यापकः भवेम वा, नाम तत्र अत्र तु दुस्थितिः ईदृशी आगता यत् यः न जानाति असौ एव प्राध्यापकः बहुधा चीयमानः अस्ति। नाम अहं स्वानुभवमपि अत्र योजयन् अस्मि, यत् अहं केवलं तत्र श्रुत्वैव न वदन् अस्मि, दृष्टिपथे भवतां समेषामपि आगतं स्यादेव। तथापि यदि संस्कृतप्राध्यापकाः एव तथा भूताः न भवेयुः, ये प्रयोक्तारः नाम कुशलाः संस्कृतस्य न भवेयुः, ज्ञानेन ते तत्र लीनाः न भवेयुः, ज्ञानमयाः ते स्वयमेव न भवेयुः, आचरणेन ते शुद्धाः स्वयमेव न भवेयुः, यदि नाम चरित्रेणैव ते यदि पतितप्रायाः एव जाताः भवेयुः, तर्हि कथं संस्कृतस्य वर्धनं स्यात्? यतोहि संस्कृतं तु सर्वथा नाम सर्वादौ नीतिं नाम शिक्षयति, चरित्रं निर्माति, चरित्रनिर्माणात् परं सर्वमपि नाम व्यवहारकौशल्यम् आगच्छति, व्यवहारकौशलं वा आगच्छति। नाम सर्वेषां गुणानाम् आविष्करणं नाम सर्वत्र जायते। सः नाम स्वस्मिन्नेव गुणानाम् आविष्करणं करोति यः संस्कृतं सम्यक् जानाति, नाम भाषायामेव न तत्र ज्ञानेन अपि जानाति, सः स्वस्मिन्नेव विकासं न कारयति, अपितु यं कमपि जनं मिलति तं प्रेरयति। तस्मात् संस्कृतस्य वस्तुतः एतस्य संस्कृतस्य वैशिष्ट्यं, प्रेरणा, स्वरूपं नाम वयम् एवम् अनुभावयितुं शक्नुमः। तर्हि अन्तिमतः नाम यतोहि मन्ये 12 नाम 30 निमेषाः मदर्थं जाताः इति, अहं सारतः एवं वदन् अस्मि यत् संस्कृताय यः प्रकल्पविशेषः अस्माभिः अत्र परिचाल्यते, नाम सर्वे शृणुयुः, सर्वे जानीयुः, सर्वे संस्कृतप्रयोक्तारः भवेयुः, अत एव संस्कृतस्य व्यवहारे नाम प्रयोगः कथं जायते, एतस्य महोदय हम लोग जा रहे हैं। अस्तु, केनचित् मन्ये मध्ये एवं कश्चित् बालकः अस्ति महोदय, क्षम्यताम्। भवतु, चिन्ता नास्ति, एकनिमेषं वदतु महोदय, भवान् वदतु।
महोदय भवतः माइक आफ् अस्ति। वस्तुतः स्वरावरोधः जातः आसीत् अतएव भवतु यद् मया उक्तमासीत् नाम संग्रह एवं कर्तुं शक्यते यत् संस्कृतस्य नाम श्रियः संवर्धनाय वस्तुतः अस्माभिः सर्वैः सम्मिल्य संस्कृतस्वरूपे यद् वैशिष्ट्यमस्ति, संस्कृतवाङ्मये यद् वैशिष्ट्यमस्ति तत् केवलं ज्ञानमाध्यमेनैव नाम तद् न प्रस्तोतव्यं, भाषामाध्यमेन अपि इत्येव मम विचारः। क्षम्यताम्, इदानीं स्वरावरोधः जातः। भवतु, धन्यवादाः। अत्र येपि माम् आहूतवन्तः अतः अन्येपि ये श्रोतारः सन्ति, इदानीं स्वरः आगतः, इदानीं येपि नाम शृण्वन्तः सन्ति तेभ्यः समेभ्यः अपि मम नाम धन्यवादः वचांसि यत् सावधानतया ते नाम श्रुतवन्तः मादृशमपि जनं। बहुशः धन्यवादाः अत्र भवद्भ्यः समेभ्यः। नमो नमः। अस्माकं सौभाग्यमस्ति महोदय भवन्तः आगतवन्तः, तर्हि अस्माकं सौभाग्यमस्ति। धन्यवादः। अस्तु, धन्यवादः। धन्यवादः महोदयाय। एका वार्ता एकमेकं कथनं निश्चयेन अस्माकं कृते प्रेरणास्पदम्, एका अनुभवः च। समयसीमा अस्मान् प्रतीक्षां न कारयति, अतः वयं समयेन सह चलामः। इतोपि अग्रे धन्यवादज्ञापनाय अहं पंकज शर्मा महोदयाय निवेदयामि। महोदय आगत्य धन्यवादज्ञापनं करोति। धन्यवादाः शशिकान्त महोदयाः। ओम रत्नाकराधौतपदां हिमालय किरीटिनीं ब्रह्मराजर्षिरत्नाढ्यां वन्दे भारतमातरं। सर्वेभ्यो नमो नमः। उत्तर प्रदेश संस्कृत संस्थानेन ऑनलाइन पाठ्यक्रम निर्माण योजनायाः अंगत्वेन संचालितानां प्रथम द्वितीय स्तरीय संस्कृत भाषा शिक्षण कक्षाणां माध्यमेन इदं प्रेरणासत्रं समाचर्यते। अस्मिन् प्रेरणासत्रेऽस्मिन् अद्य अस्माकं सौभाग्यमासीत् यत् संस्कृतस्य परम विद्वांसः अस्माकं मध्ये समागताः सन्ति। तावतहं वक्तारूपेण समागतेभ्यः सेंट स्टीफन महाविद्यालयस्य पूर्व सहायकाचार्येभ्यः तथा वर्तमाने डिली न्यूज़ इत्यस्य वरिष्ठ संस्कृत प्रवाचकेभ्यः डॉक्टर नारायण दत्त मिश्र वर्येभ्यः हार्दं धन्यवादं विज्ञापयामि। महोदयानां जीवनानुभवं, संस्कृतानुभवं, शैक्षिकानुभवं श्रुत्वा वयं सर्वेपि प्रेरिताः। सत्यमेव उक्तं महोदयैः यत् एतत्तु अस्माकं प्रथमं सोपानम् अस्ति, अन्तिमं न। अन्तिमं लक्ष्यं तु अस्माकं दूरम् अस्ति। वयं सर्वेपि तदर्थं प्रयासरताः भवेम। अतः महोदयाः अस्माकं मार्गदर्शनं कृतवन्तः, अस्मान् प्रेरितवन्तः। अतः महोदयेभ्यः धन्यवादाः। अस्मिन्नेव क्रमे अस्य सत्रस्य प्रेरणादायकेभ्यः, अस्मत् संरक्षकेभ्यः, मान्य निदेशकवर्येभ्यः, विनय श्रीवास्तव वर्येभ्यः अपि धन्यवादं विज्ञापयामि। महोदयाः अस्माकं मध्ये मध्ये आगच्छन्ति, अस्माकम् उत्साहं वर्धयन्ति। तदर्थं महोदयेभ्यः अपि धन्यवादाः। संस्थानेन सञ्चालितायाः समग्र संभाषण योजनायाः पर्यवेक्षणं यः करोति तेभ्यः योजना सर्वेक्षकेभ्यः भगवान् सिंहवर्येभ्यः अपि धन्यवादं विज्ञापयामि। महोदयानां प्रेरणया, आशीर्वादेन, तेषां कुशल नेतृत्वेन वयं सर्वेपि कार्यरताः। अस्मिन्नेव क्रमे समग्रे तादृश प्रशिक्षण प्रमुखेभ्यः श्री सुधिष्ठ कुमार मिश्र वर्येभ्यः हार्दं धन्यवादं विज्ञापयामि। अस्याः
योजनायाः समन्वयने कक्षा प्रबन्धने च निरन्तरं निरतेभ्यः प्रशिक्षण समन्वयकेभ्यः धीरज मैठानी वर्येभ्यः, निरंजन वर्येभ्यः, श्री सुश्री राधा शर्मा महोदयाभ्यः च एतेभ्योऽपि धन्यवादं विज्ञापयामि। तत् सत्र संचालने सहकृतवद्भ्यः सर्वेभ्यः प्रशिक्षक बान्धवेभ्यः, शशिकांत वर्येभ्यः, गणेश दत्त द्विवेदी वर्येभ्यः, लल्लन बाबू महोदयेभ्यः, अमित तिवारी महोदयेभ्योऽपि धन्यवादं विज्ञापयामि। अस्मिन् कार्यक्रमे ये मंगलाचरणं, गीतिकां, प्रतिभा प्रदर्शनम् इति प्रतिभा प्रदर्शनादिषु कार्येषु ये भागं गृहीतवन्तः तेभ्यः सर्वेभ्यः शिक्षार्थिभ्यः, अन्येभ्यः उपस्थितेभ्यः सामाजिकेभ्यो अपि सर्वेभ्यो धन्यवादं विज्ञापयामि। पुनरेकवारं सर्वेभ्यो धन्यवादाः। धन्यवादाः। पंकज महोदयाय धन्यवादः। अग्रिमे एतस्य सत्रस्य समाप्त्यर्थं शान्तिमन्त्रेण अहं निवेदयामि गौर्यै। गौरी भगिनी आगच्छति शान्तिमन्त्रेण एतत् सत्रं समापयति। महोदय। नगरे नगरे ग्रामे ग्रामे विलसतु संस्कृतवाणी, सदने सदने जन जन वदने जयतु चिरं कल्याणी। सत्यशील सौंदर्य समीरा ज्ञान जलागति सारा, छल छल कल कल प्रवहति दिशि दिशि पावन संस्कृत धारा। नगरे नगरे ग्रामे ग्रामे विलसतु संस्कृत वाणी, सदने सदने जन जन वदने जयतु चिरं कल्याणी। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। धन्यवादः सर्वेभ्यः। जयतु संस्कृतं, जयतु भारतम्।